ॐ नमश्चण्डिकायै क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां सचीपतेः त्रैलोक्यं यज्ञभागाश्च हृतामदबलाश्रयात् तावेव सूर्यतां तद्धुदधिकारं तथैन्दवम् कौभेरमथयाम्यं च चक्राते वरुणस्य च तावेव पवनर्धिं च चक्रतुर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः हृताधिकारास्तेषां स्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजितां तयास्माकं वरो दत्तो यथा पच्छुस्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा